श्री श्रीराघवेन्द्रमङ्गलाष्टकम् श्रीमद््रामपादारविन्दमधुपः श्रीमद्वंशादिपः सच्चिष्योडुगणोडुपः श्रित जगद्गीर्वाणसत्पादपः अत्यर्थं मनसा कृताच्युतजपः पापान्धकारातपः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्या ध्रुवम् मङ्गलम् कर्मं दीन्द्र सुधीन्द्रसद्गुरुकराम्भोजोद्भवः सन्ततम् प्राज्यध्यानवशीकृताखिलजगद्वास्तव्यलक्ष्मीधवः सच्छास्त्रादिविधूषकाखिलमृषावादीभकण्ठीरवः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्या ध्रुवं मङ्गलम् सालङ्कारककाव्यनाटककलाकाणादपातञ्जला त्रैयत्तस्मृतिजैमिनीय कविता सङ्गीतपारङ्गतः विप्रक्षत्रविडङ्घ्रिजातमुखरानेकप्रजा सेवितः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्या ध्रुवं मङ्गलम् रङ्गोत्तुङ्गतरङ्गमङ्गलकरा श्रीतुङ्गभद्रातटा त्यक्सद्विजपुङ्गवालय लसन्मन्त्रालयाख्ये पुरे नव्येन्द्रो फलनीलभव्यकरसद्बृन्दावनान्तर्गतः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कूर्या ध्रुवं मङ्गलम् विद्वद्राजशिरः किरीटखचिता नड्योरुरत्नप्रभा रागाघोगः पादुकाद्वयचरः पद्माक्षमालाधरः रक्ताम्बराडम्बरः श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कोर्याध्रुवं मङ्गलं यद्वृन्दावनसत्प्रदक्षिणनमस्काराभिषेकस्तुतिध्यानाराधनमृद्ध्विलेपणमुखानेकोपचारान् सदा कारंकारमभिप्रयान्ति चतुरो लोका पुमार्थां सदा श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कूर्या ध्रुवम् मङ्गलम् वेदव्यासमुनीशमध्वयतिराट्टीकार्यवाक्यामृतम् ज्ञात्वा द्वैतमतम् हलाहलसमम् त्यक्त्वा समाख्याप्तये सङ्ख्यावत्सुखदाम् दशोपनिषदाम् व्याख्यां समाख्यान्मुदा श्रीमत्सद्गुरुराघवेन्द्रयतिराट् कुर्या ध्रुवम् मङ्गलम् श्रीमद्वैष्णवलोकजालकगुरुः श्रीमत्परीव्राड्गुरुः शास्त्रे देव देवगुरुः श्रीतामरतरुः प्रत्योह गोत्रस्वरुः शिरुस्तथा जितवरुः सत्सौख्यसम्पत्कुरुः यतिराट् कूर्या ध्रुवम् मङ्गलम् यः सन्ध्यास्वनिशम् गुरोर्यतिपते सन्मङ्गलास्याष्टकम् सद्यः पापहरम् स्वसेविदुषाम् भक्त्यैतदा भाषितम् भक्त्या वक्ति सुसम्पदम् शुभपदम् दीर्घायुरारोग्यकम् कीर्तिं पुत्रकळत्रबान्धवसुहृन्मूर्तिर्प्रयाति ध्रुवम् इति श्रीमदप्पणाचार्यकृतश्रीराघवेन्द्रमङ्गलाष्टकं सम्पूर्णम्